श्री परमात्मने नमः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः अर्जुन विषादयोगवु धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः मामक पाण्डवाश्चैव किमकुर्वत सञ्जया। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यामुपसङ्गम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यान् महतीं च व्यूढां द्रुपदपुत्रेणां तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टा ये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्ते त्यक्च जीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षन् गुरुवृद्धपितामहान् सिंहनादं विनद्योच्वैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः तस्यैवाभ्यहन्यन्ता शशब्दस्तु मूलोऽभवत् तत श्वेतैरहैर्युक्ते महसि चन्दने स्थितौ माधव पाण्डवाश्चैव दिव्यौ शङ्कौ प्रदध्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्कं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकीश्च पराजिताः नृपद्रौ द्रौपदेयाश्च सर्वश पृथिवीपते सौभद्रश्च महाबाहू शङ्कां दद्मु पृथक् पृथक् स घोषोदात्तराष्ट्राणां हृदयानि व्यधारयत् नवश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यमिदमाह महीपते सेनयो अर्जुन उवाच सेनोयोरुभयोर्मध्ये रथं स्थापय मे अच्युता यावरेत्तान्निरीक्षेऽहं योद्धुकामनवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योच्यमानानवेक्षेऽहं ये एतेऽत्र समागताः धातराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारता सेनयोरु
स्थापयित्वा रथोत्तमम् भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थवश्येत।